ओम शङ्कराय नमः। ओम शूलपाणिने नमः। ओम खड्गभाङ्गिने नमः। ओम विष्णुवल्लभाय नमः। ओम श्रीविष्टाय नमः। ओम अम्बिकानाथाय नमः। ओम शतकण्ठाय नमः। ओम शिवाप्रियाय नमः। ओम उग्राय नमः। ओम कपालिने नमः। ओम कामार्ये नमः। ओम अण्डकारसुरसूदनाय नमः। ओम गङ्गाधराय नमः। ओम ललाटाक्ष्याय नमः। ओम कालकालाय नमः। ओम कृपानिधे नमः। ओम भीमाय नमः। ओम परशुहस्ताय नमः। ओम मृगपाणिने नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम कवचिने नमः। ओम कठोराय नमः। ओम त्रिपुरान्तुकाय नमः। ओम रसांगाय नमः। ओम वृषभारूढाय नमः। ओम भस्मोधूढविग्रहाय नमः। ओम सामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रयमूर्ते नमः। ओम अवनीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मने नमः। ओम सूर्यगणविलोचनाय नमः। ओम हविगे नमः। ओम यज्ञमयाय नमः। ओम पंचवक्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणनाथाय नमः। ओम प्रजापते नमः। ओम हिरण्यदुर्दशे नमः। ओम दुर्दर्शाय नमः। ओम गिरीशाय नमः। ओम अनघाय नमः। ओम भुजंगभूषणाय नमः। ओम भरगाय नमः। ओम गिरिधन्मने नमः। ओम गिरिप्रियाय नमः। ओम अष्टमूर्ते नमः। ओम अनेकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम घण्डवरसवे नमः। ओम अजाय नमः। पाशविमोचनाय नमः। ओम कृतवासरे नमः। ओम पुराराते नमः। ओम भगवते नमः। ओम प्रमथाधिपाय नमः। थोड़ा दे दीजिए। ओम महामृत्युंजय देवाय नमः। ओम सूक्ष्मतनमे नमः। ओम जगद्व्यापिने नमः। ओम जगद्गुरुवे नमः। ओम व्योमकेशाय नमः। ओम महासेनाय नमः। ओम जनकाय नमः। चारुविक्रणाय नमः। ओम रुद्राय नमः। ओम भूतपते नमः। ओम स्थाणवे नमः। ओम हिरवदन्याय नमः। ओम दिगंबराय नमः। ओम मृडाय नमः। ओम पशुपते नमः। ओम देवाय नमः। ओम महादेवाय नमः। ओम अभ्याय नमः। ओम हरये नमः। पुष्पदन्तविते नमः। ओम भगनेत्रविते नमः। अपुवर्गप्रदाय नमः। ओम अनंताय नमः। लक्ष्याधरहराय नमः। ओम सहस्राक्ष्याय नमः। ओम तारकाय नमः। ओम हराय नमः। ओम हरये नमः। ओम सहस्रपदे नमः। सब चढ़ा देंगे सांब सदाशिव परमेश्वर महामृत्युंजय देवाय नमो नमः।